शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। हरे रामेति कृष्णेति नाम संकीर्तनं सदा लोकक्षेमाय कुर्वन्तं प्रेमिकं सद्गुरुं भजे। देवदेव जगन्नाथा पुण्यश्रवणकीर्तना सप्ताहश्रवणं देवा सफलं कुरु सर्वदा। मनोरथो मदीयोऽयं सफलः सर्वदा त्वया निर्विघ्नेनैव कर्तव्यः दासोऽहं तव केशव। शुकरूपप्रबोधज्ञा सर्वशास्त्रविशारदा एतत्कथाप्रकाशेन मदज्ञानं विनाशय। भवे भवे यदा भक्तिः पादयो तव जायते तदा कुरुष्व देवेश नाथस्त्वं नो यतः प्रभुः। नाम संकीर्तनं यस्य सर्वपापप्रणाशनं प्रणामो दुःखशमनः तं नमामि हरिं परम्। संसारसागरं मग्ने दीनं मां करुणानिधे कर्मग्राहगृहीताङ्गं मामुद्धर भवार्णवात्। श्रीमद्भागवताख्योऽयं प्रत्यक्षकृष्ण एव हि स्वीकृतोऽसि मया नाथ मुक्त्यर्थं भवसागरे। जन्माद्यस्य यतोऽन्वयादितरतश्च अर्थेषु अभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। कस्मै येन विभासितोऽयमतुलं ज्ञानप्रदीपः पुरा तद्रूपेण च नारदाय मुनये कृष्णाय तद्रूपिणा। योगीन्द्राय तदात्मनाथ भगवद्राताय कारुण्यतः तच्छुद्धं विमलं विशोकममृतं सत्यं परं धीमहि। धर्मः प्रोज्झितकैतवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तत्क्षणात्। निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातर आजुहाव पुत्रेति तन्मयतया तरवोऽभिनेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि। यस्वानुभावमखिलश्रुतिसारमेकम् अध्यात्मदीपम् अतितितीर्षतां तमोऽन्धम् संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुं मुनीनां। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नुमः। कृष्णाय वासुदेवाय
देवकी नन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्घ्रये। पीताम्बरं करविराजितशङ्खचक्र कौमोदकीं सरसिजं करुणासमुद्रं राधासहायम् अतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। सत्यव्रतं सत्यपरं त्रिसत्यं सत्यस्य योनिं निहितं च सत्ये सत्यस्य सत्यं ऋतसत्यनेत्रं सत्यात्मकं त्वां शरणं प्रपन्नाः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। अथ श्रीमद्भागवते तृतीयस्कन्धे एकविंशोऽध्यायः। विदुर उवाच स्वायम्भुवस्य च मनोः वंशः परमसम्मतः कथ्यतां भगवन् यत्र मैथुनेन येधिरे प्रजाः प्रियव्रत उत्तानपादौ सुतौ स्वायम्भुवस्य वै यथा धर्मं जुगुपतुः सप्तद्वीपवतीं महीं तस्य वै दुहिता ब्रह्मन् देवहूति इति विश्रुता पत्नी प्रजापतेः उक्ता कर्दमस्य त्वया अनघ तस्यां स वै महायोगी युक्तायां योगलक्षणैः ससर्ज कतिधा वीर्यं तन्मे शुश्रूषवे वद रुचिः यो भगवान् ब्रह्मन् दक्षो वा ब्रह्मणसुतः यथा ससर्ज भूतानि लब्ध्वा भार्यां च मानवीं मैत्रेय उवाच प्रजाः सृजेति भगवान् कर्दमः ब्रह्मणा उदितः सरस्वत्यां तपः तेपे सहस्राणां समादश ततः समाधियुक्तेन क्रिया योगेन कर्दमः सम्प्रपेदे हरिं भक्त्या प्रपन्न वरदाशुषं तावत् प्रसन्नः भगवान् पुष्कराक्षः कृते युगे दर्शयामास तं क्षत्तः शाब्दं ब्रह्म दधद्वपुः सतं विरजम् अर्काभं सितपद्म उत्पलस्रजं स्निग्ध नील अलकव्रात वक्त्राब्जं विरजः अम्बरं किरीटिनं कुण्डलिनं शङ्खचक्र गदाधरं श्वेत उत्पल क्रीडनकं मनः स्पर्श स्मित ईक्षणं विन्यस्त चरण अम्भोजम् अंसदेशे गरुत्मतः दृष्ट्वा खे अवस्थितं वक्षः श्रियं कौस्तुभकन्धरं जातहर्षः
अपतत् मूर्ध्ना क्षितौ लब्ध मनोरथः गीर्भिः तु अभ्यगृणात् प्रीतिस्वभाव आत्मा कृताञ्जलिः। ऋषिरुवाच जुष्टं बत अद्य अखिलसत्त्वराशेः सांसिध्यम् अक्ष्णोस्तव दर्शनात् नः यत् दर्शनं जन्मभिः ईड्य सद्भिः आशासते योगिनः रूढयोगाः ये मायया ते हतमेधसः त्वत् पादारविन्दं भवसिन्धुपोतम् उपासते कामलवाय तेषां रासीश कामात् निरये अपि ये स्युः तथा स च अहं परिवोढुकामः समानशीलां गृहमेधधेनुम् उपेयिवान् मूलम् अशेषमूलं दुराशयः कामदुघ अङ्घ्रिपस्य प्रजापतेः ते वचसा अधीश तन्त्या लोकः किल अयं कामहतः अनुबद्धः अहं च लोकानुगतः वहामि बलिं च शुक्ल अनिमिषाय तुभ्यं लोकान् च लोकानुगतान् पशून् च हित्वा श्रिताः ते चरण आतपत्रं परस्परं त्वद्गुणवाद सीधूपीयूष निर्यापित देहधर्माः न ते अजर अक्ष भ्रमिः आयुः येषां त्रयोदशारं 300 षष्टिपर्व षट् नेम्नि अनन्तच्छदि यत् तृणाभि करालस्रोतः जगद् अच्छिद्य धावत् एकः स्वयं सञ्जगतः सिसृक्षया अद्वितीयया आत्मन् अधियोगमायया सृजसि अधः पासि पुनः ग्रसिष्यसे यथा ऊर्णनाभिः भगवन् स्वशक्तिभिः न एतद् बत अधीश पदं तव ईप्सितं यन्मायया नः तनुषे भूतसूक्ष्मम् अनुग्रहायाः तु अपि यर्हि मायया लसत् तुलस्या तनुवा विलक्षितः तं त्वा अनुभूत्या उपरतक्रियार्थं स्वमायया वर्तित लोकतन्त्रं नमामि अभीक्ष्णं नमनीय पादसरोजम् अल्पीयसि कामवर्षम् ऋषिरुवाच इति अव्यलीकं प्रणुतः अब्जनाभः तम् आबभाषे वचसा अमृतेन सुपर्णपक्षः उपरि रोचमानः प्रेमस्मित उद्वीक्षण विभ्रमद् भ्रूः श्रीभगवानुवाच विदित्वा तव चैत्यं मे पुरा एव समयोजि तत् यदर्थम् आत्मनियमैः त्वया एव अहं समर्चितः न वै जातु मृषा एव स्यात् प्रजा अध्यक्ष मद् अर्हणं भवद्विधेषु अतितरां मयि सङ्गृभीत आत्मनां प्रजापतिसुतः सम्राण्मनुः विख्यात मङ्गलः ब्रह्मावर्तं यः अधिवसन् शास्ति सप्त अर्णवां महीं स च इह विप्रराजर्षिः
महिष्या शतरूपया आयास्यति दिदृक्षुः त्वां परश्वः धर्मकोविदः आत्मजाम् असितापाङ्गीं वयः शीलगुणान्वितां मृगयन्तीं पतिं दास्यति अनुरूपाय ते प्रभो समाहितं ते हृदयं यत्रेमान् परिवत्सरान् सा त्वां ब्रह्मन् नृपवधूः काममाशु भजिष्यति यात आत्मभृतं वीर्यं नवधा प्रसविष्यति वीर्ये त्वदीये ऋषय आधास्यन्ति अञ्जसा आत्मनः त्वं च सम्यग् अनुष्ठाय निदेशं म उषत्तमः मयि तीर्थीकृत अशेषक्रियार्थः मां प्रपत्स्यसे कृत्वा दयां च जीवेषु दत्त्वा च अभयम् आत्मवान् मयि आत्मानं सह जगत् द्रक्ष्यसि आत्मनि च अपि मां सह अहं स्व अंशकलया त्वद्वीर्येण महामुने तव क्षेत्रे देवहूत्यां प्रणेष्ये तत्त्वसंहितां मैत्रेय उवाच एवं तम् अनुभाष्य अथ भगवान् प्रत्यग् अक्षजः जगाम बिन्दुसरसः सरस्वत्या परिश्रितात् निरीक्षतः तस्य यया अवशेष सिद्धेश्वर अभिष्टुत सिद्धमार्गः आकर्णयन् पत्ररथ इन्द्रपक्षैः उच्चारितं स्तोमम् उदीर्णसाम अथ सम्प्रस्थिते शुक्ले कर्दमो भगवान् ऋषिः आस्ते स्म बिन्दुसरसि तं कालं प्रतिपालयन् मनुः स्यन्दनम् आस्थाय शातकौम्भपरिच्छदम् आरोप्य स्वां दुहितरं सभार्यः पर्यटन् महीं तस्मिन् सुधन्वन् अहनि भगवान् यत् समादिशत् उपायाद् आश्रमपदं मुनेः शान्तव्रतस्य तत् यस्मिन् भगवतः नेत्रात् न्यपतन् अश्रुबिन्दवः कृपया सम्परीतस्य प्रपन्ने अर्पितया भृशम् तद्वै बिन्दुसरः नाम सरस्वत्या परिप्लुतं पुण्यं शिव अमृतजलं महर्षिगणसेवितं पुण्यद्रुमलताजालैः कूजत् पुण्यमृगद्विजैः सर्वर्तुफलपुष्पाढ्यं वनराजि श्रियान्वितं मत्तद्विजगणैः घुष्टं मत्तभ्रमरविभ्रमं मत्तबर्हि नटाटोपम् आह्वयन् मत्तकोकिलं कदम्ब चम्पका शोक करञ्ज बकुलासनैः कुन्द मन्दार कुटजैः चूतपोतैः अलङ्कृतं कारण्डवैः प्लवैः हंसैः कुररैः जलकुक्कुटैः सारसैः चक्रवाकैः च चकोरैः वल्गुकूजितं तथा एव हरिणैः क्रोडैः श्वाविद् गवयकुञ्जरैः
गोपुच्छैः हरिभिः मर्कैः नकुलैः नाभिभिः वृतं प्रविश्य तत् तीर्थवरम् आदिराजः सः आत्मजः ददर्श मुनिमासीनं तस्मिन् हुतहुताशनं विद्योतमानं वपुषा तपसि उग्रयुजा चिरं न अतिक्षामं भगवतः स्निग्ध अपाङ्ग अवलोकनात् तद्व्याहृत अमृत कलापीयूष श्रवणेन च प्रांशुं पद्मपलाशाक्षं जटिलं चीरवाससम् उपसंश्रित्य मलिनं यथा अर्हणम् असंस्कृतम् अथ उटजम् उपायातं नृदेवं प्रणतं पुरः सपर्यया पर्यगृह्णात् प्रतिनन्द्य अनुरूपया गृहीत अर्हणम् आसीनं संयतं प्रीणयन् मुनिः स्मरन् भगवत् आदेशम् इति आह श्लक्ष्णया गिरा नूनं चङ्क्रमणं देव सतां संरक्षणाय ते वधाय च असितां यः त्वं हरेः शक्तिर्हि पालिनी यः अर्क इन्दु अग्नि इन्द्र वायुनां यमधर्म प्रचेतसां रूपाणि स्थान आधत्से तस्मै शुक्लाय ते नमः न यदा रथम् आस्थाय जैत्रं मणिगण अर्पितं विस्फूर्झत् चण्डकोदण्डः रथेन त्रासयन् अघान् स्वसैन्यचरणक्षुण्णं वेपयन् मण्डलं भुवः विकर्षन् बृहतीं सेनां पर्यटसि अंशुमान् इव तदा एव सेतवः सर्वे वर्ण आश्रम निबन्धनाः भगवत् रचिता राजन् भिद्येरन् बत दस्युभिः अधर्मः च समेधेत लोलुपैः व्यङ्कुशैः नृभिः शयाने त्वयि लोकः अयं दस्युग्रः तो विनङ्क्ष्यति अथा अपि पृच्छे त्वां वीर यदर्थं त्वम् इह आगतः तद्वयं निर्व्यलीकेन प्रतिपद्याम् अहे हृदा इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे एकविंशोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। अथ श्रीमद्भागवते तृतीयस्कन्धे एकविंशोऽध्यायः। विदुर उवाच स्वायम्भुवस्य च मनोर्वंशः परमसम्मतः कथ्यतां भगवन् यत्र मैथुनेनैधिरे प्रजाः प्रियव्रतोत्तानपादौ सुतौ स्वायम्भुवस्य वै यथा धर्मं जुगुपतुः सप्तद्वीपवतीं महीं तस्य वै दुहिता ब्रह्मन्
देवहूतीति विश्रुता पत्नी प्रजापतेरुक्ता कर्दमस्य त्वया नघ तस्यां स वै महायोगी युक्तायां योगलक्षणैः ससर्जकतिधा वीर्यं तन्मे शुश्रूषवे वद रुचिर्यो भगवान् ब्रह्मन् दक्षो वा ब्रह्मणः सुतः यथा ससर्ज भूतानि लब्ध्वा भार्यां च मानवीं मैत्रेय उवाच प्रजासृजेति भगवान् कर्दमो ब्रह्मणोदितः सरस्वत्यां तपस्तेपे सहस्राणां समादश ततः समाधियुक्तेन क्रियायोगेन कर्दमः सम्प्रपेदे हरिं भक्त्या प्रपन्नवरदाशुषं तावत् प्रसन्नो भगवान् पुष्कराक्षकृते युगे दर्शयामास तं क्षत्तः शाब्दं ब्रह्म दधद्वपुः सतं विरजमर्काभं सितपद्मोत्पलस्रजं स्निग्धनीलालकव्रातवक्त्राब्जं विरजोऽम्बरं किरीटिनं कुण्डलिनं शङ्खचक्रगदाधरं श्वेतोत्पलक्रीडनकं मनस्पर्शस्मिते क्षणं विन्यस्तचरणाम्भोजमंसदेशे गरुत्मतः दृष्ट्वाख्येव स्थितं वक्षः श्रियं कौस्तुभकन्धरं जातहर्षोपतन्मूर्ध्ना क्षितौ लब्धमनोरथः गीर्भिस्त्वभ्यगृणात् प्रीतिस्वभावात्मा कृताञ्जलिः ऋषिरुवाच दुष्टं पताद्याखिलसत्त्वराशेः सांसिध्यमक्ष्णोस्तव दर्शनान्नः यद्दर्शनं जन्मभिरीड्य सद्भिः आशासते योगिनो रूढयोगाः ये मायया ते हतमेधसस्त्वत् पादारविन्दं भवसिन्धुपोतम् उपासते कामलवायतेषां राशीशकामान्निरयेऽपि ये स्युः तथा स चाहं परिवोढुकामः समानशीलां गृहमेधधेनुम् उपेयिवान्मूलमशेषमूलं दुराशयकामदुघाङ्घ्रिपस्य प्रजापतेस्ते वचसाधीशतन्त्या लोककिलायं कामहतोऽनुबद्धः अहं च लोकानुगतो वहामि बलिं च शुक्लानिमिषाय तुभ्यं लोकांश्च लोकानुगतान् पशूंश्च हित्वा श्रितांस्ते चरणातपत्रं परस्परं त्वद्गुणवादसीधुपीयूषनिर्यापित देहधर्माः न ते जराक्षभ्रमिरायुरेषां त्रयोदशारं 360 षण्णेम्यनन्तच्छदि यत्रिणाभि करालस्रोतो जगदाच्छिद्य धावत् एकस्वयं सञ्जगतस्य सृक्षया द्वितीयया आत्मन्नधियोगमायया सृजस्य दः पासि पुनर्ग्रसिष्यसे यथोर्णनाभिर्भगवन् स्वशक्तिभिः नैतद्बताधीशपदं तवेप्सितं यन्मायया नस्तनुषे भूतसूक्ष्मम् अनुग्रहायास्त्वपि यर्हि मायया लसत्तुलस्यातनुवा विलक्षितः तं त्वानुभूत्योपरतक्रियार्थं
स्वमायया वर्तितलोकतन्त्रं नमाम्यभीक्ष्णं नमनीयपादसरोजमल्पीयसि कामवर्षम्। ऋषिरुवाच इत्यव्यळीकं प्रणुतोऽब्जनाभः तमाबभाषे वचसामृतेन सुपर्णपक्षोपरि रोचमानः प्रेमस्मितोद्वीक्षणविभ्रमद्भ्रूः। श्रीभगवानुवाच विदित्वा तव चैत्यं मे पुरैव समयोजितत् यदर्थमात्मनियमैः त्वयैवाहं समर्चितः। न वै जातुमृषैव स्यात् प्रजाध्यक्षमदर्हणं भवद्विधेष्वतितरां मयि सङ्गृभीतात्मनां। प्रजापतिसुतः सम्राण्मनुः विख्यातमङ्गलः ब्रह्मावर्तं योधिवसन् शास्ति सप्तार्णवां महीं। स चेह विप्रराजर्षिर्महिष्या शतरूपया आयास्यति दिदृक्षुस्त्वां परश्वो धर्मकोविदः। आत्मजामसि तापाङ्गीं वयःशीलगुणान्वितां मृगयन्तीं पतिं दास्यत्यनुरूपायते प्रभो। समाहितं ते हृदयं यत्रेमान् परिवत्सरान् सा त्वां ब्रह्मन्नृपवधूः काममाशु भजिष्यति। यात आत्मभृतं वीर्यं नवधा प्रसविष्यति वीर्ये त्वदीये ऋषय आधास्यन्त्यञ्जसात्मनः। त्वं च सम्यगनुष्ठाय निदेशम् अवुषत्तमः मयि तीर्थीकृता शेषक्रियार्थो मां प्रपत्स्यसे। कृत्वा दयां च जीवेषु दत्त्वा चाभयमात्मवान् मय्यात्मानं सहजगत् द्रक्ष्यस्यात्मनि चापि मां। सहाहं स्वां शकलया त्वद्वीर्येण महामुने तव क्षेत्रे देवहूत्यां प्रणेष्ये तत्त्वसंहितां। मैत्रेय उवाच एवं तमनुभाष्याथ भगवान् प्रत्यगक्षजः। जगामबिन्दुसरसः सरस्वत्या परिश्रितात् निरीक्षितस्तस्य ययावशेषसिद्धेश्वर अभिष्टुतसिद्धमार्गः। आकर्णयन् पत्ररथेन्द्रपक्षैरुच्चारितं स्तोममुदीर्णसाम। अथः सम्प्रस्थिते शुक्ले कर्दमो भगवान् ऋषिः आस्ते स्म बिन्दुसरसि तं कालं प्रतिपालयन्। मनुस्यन्दनमाष्ठाय शातकौम्भपरिच्छदम् आरोप्य स्वां दुहितरं सभार्यः पर्यटन्महीं। तस्मिन् सुधन्वन्नहनि भगवान् यत्समादिशत् उपायादाश्रमपदं मुनेः शान्तव्रतस्य तत्। यस्मिन् भगवतो नेत्राण्यपतन्नश्रुबिन्दवः कृपया सम्परीतस्य प्रपन्नेऽर्पितया भृशम्। तद्वै बिन्दुसरो नाम सरस्वत्या परिप्लुतं पुण्यं शिवामृतजलं महर्षिगणसेवितं। पुण्यद्रुमलता जालैः कूजत्पुण्यमृगद्विजैः सर्वर्तुफलपुष्पाढ्यं वनराजिश्रियान्वितं। मत्तद्विजगणैर्घुष्टं मत्तभ्रमरविभ्रमं मत्तबर्हिनटाटोपमाह्वयन्मत्तकोकिलं।
कदम्बचम्पकाशोककरञ्जबकुलासनैः कुन्दमन्दारकुटजैश्चूतपोतैरलङ्कृतं कारण्डवैः प्लवैर्हंसैः कुररैर्जलकुक्कुटैः सारसैश्चक्रवाकैश्च चकोरैर्वल्गुकूजितं तथैव हरिणैः क्रोडैः श्वाविद्गवयकुञ्जरैः गोपुच्छैर्हरिभिर्मर्कैः नकुलैर्नाभिभिर्वृतं प्रविश्य तत्तीर्थवरमादिराजः सहात्मजः ददर्श मुनिमासीनं तस्मिन् हुतहुताशनं विद्योतमानं वपुषा तपस्युग्रयुजाचिरं नातिक्षामं भगवतः स्निग्धापाङ्गावलोकनात् तद्व्याहृतामृतकलापीयूषश्रवणेन च प्रांशुं पद्मपलाशाक्षं जटिलं चीरवाससम् उपसंश्रित्य मलिनं यथार्हणमसंस्कृतम् अथो जटमुपायातं नृदेवं प्रणतं पुरः सपर्यया पर्यगृह्णात् प्रतिनन्द्यानुरूपया गृहीतार्हणमासीनं संयतं प्रीणयन्मुनिः स्मरन् भगवदादेशमित्याह श्लक्ष्णया गिरा नूनं चङ्क्रमणं देवसतां संरक्षणाय ते वधाय चासतां यस्त्वं हरेः शक्तिर्हि पालिनी योऽर्केन्द्वग्नीन्द्रवायूनां यमधर्मप्रचेतसां रूपाणि स्थान आधत्से तस्मै शुक्लाय ते नमः न यदा रथमास्थाय जैत्रं मणिगणार्पितं विस्फूर्जच्छण्डको दण्डो रथेन त्रासयन्नघान् स्वसैन्यचरणक्षुण्णं वेपयन्मण्डलं भुवः विकर्षन् बृहतीं सेनां पर्यटस्यंशुमानिव तदैव सेतव सर्वे वर्णाश्रमनिबन्धनाः भगवद्रचिता राजन् भिद्येरन् बतदस्युभिः अधर्मंश्च समेधेत लोलुपैर्व्यङ्कुशैर्नृभिः शयाने त्वयि लोकोऽयं दस्युग्रस्तो विनङ्क्ष्यति अथापि पृच्छे त्वां वीर यदर्थं त्वमिहागतः तद्वयं निर्व्यलीकेन प्रतिपद्यामहे हृदा इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे एकविंशोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।